तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे इन्द्रस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं हिरण्यवर्णां हरिणीं सुवर्णरेतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावहतां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं अष्टपूर्वामृतपद्यां हस्तिनानि प्रबोधिनीं श्रियं देवीं पक्वये श्रीर्मा देवी सुतां तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तत्पेन्तीं पद्मे स्थितां पद्मपूर्णां तां ह्योपक्वे श्रियं तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टां दारां तां पद्मिनीं शरणमहं प्रोद्ये लक्ष्मीर्मे निश्चितां तां वृणे तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधविल्वा तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः ॐ तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं उपैतु मां देवसख्यः कीर्तिश्चमनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुग्ध्यं ददातु मे तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीर्नाचयाम्यहं अभूतमनुबुद्धिं च सर्वान्निमितमे गृहात् तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं गन्धद्वारान्तरादर्शां नित्यपुष्टाङ्गरेष्णीं ईश्वरीं सर्वभूतानां तामिहोपक्वे श्रियं तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं काम्यं मनसः काममाकोतिं वाचः सत्यमतिमहि प्रोणां रूपमन्न शिवश्रेष्ठे तं तः तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं कर्दमेण प्रजाभूता मयि सम्भव कर्तमाश्रियं वासि मे कुले मातरं पद्मान्यं तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं नजस्र आपस्सयन्तस्निग्धानि च क्लीदुस्मे गृहेण च देवीं मातरं श्रियं वासि मे कुले तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं आर्द्रां पुष्करिणीं पुष्टिवर्णां देवमाल्यं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावहतां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं आर्द्रां यः करणीं निष्टिं पिङ्गलां पद्मावलीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतङ्गावो दास्योश्वाने विन्दे जङ्गामश्वमृतानहं तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वमृतानहं स्वाहा।